ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ವಿಶಾಖ ನಕ್ಷತ್ರದ ಮಂಗಳವಾರ. ವಿಶಾಖ ನಕ್ಷತ್ರದ ಅಧಿದೇವತೆ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರು. ಹಾಗಾಗಿ ನಾನು ಇವತ್ತು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸ್ತಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ 108 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆಗಳೆಲ್ಲ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಬಗೆಹರಿಯುತ್ತವೆ. ಮನಸ್ಸಿನಲ್ಲಿರುವ ಕಿರಿಕಿರಿಗಳು ದೂರವಾಗ್ತವೆ. ಪಾಪಗಳೆಲ್ಲ ಭಸ್ಮವಾಗಿ ಹೋಗ್ತವೆ. ಮನಸ್ಸಿಗೆ ಪ್ರಸನ್ನತೆ ದೊರೆಯುತ್ತದೆ. ಮಕ್ಕಳ ಭವಿಷ್ಯ ಉತ್ತಮವಾಗಿರ್ತದೆ ಮತ್ತು ನಿವಾಸದಲ್ಲಿರುವ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶಿವದೇವರು ಯಾವ ಭೂಷಣವನ್ನು ಧರಿಸುತ್ತಾರೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ನಾಗ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಕ್ಷ್ಮೀದೇವಿ. ಲಕ್ಷ್ಮೀದೇವಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ತಂದೆ ಯಾರು? ಎ ಶ್ರೀ ಬ್ರಹ್ಮದೇವರು, ಬಿ ಶ್ರೀ ವಿಷ್ಣುದೇವರು, ಸಿ ಶ್ರೀ ಶಿವದೇವರು, ಡಿ ಶ್ರೀ ಇಂದ್ರದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವಿಶಾಖ ನಕ್ಷತ್ರ ವಿಶೇಷ ಸುಬ್ರಹ್ಮಣ್ಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳ್ವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರೇ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. कृपावारि कलोभास्वत्कटाक्षं विराजन्मनोहां शोणाम्बुजाक्षं प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्। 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 कृपावारि कलोभास्वत्कटाक्षं विराजन्मनोहां शोणाम्बुजाक्षं। प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्। कृपावारीकलोभास्वत्कटाक्षं विराजन्मनोहां शोणाम्बुजाक्षम्। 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 प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्। कृपावारीकलोभास्वत्कटाक्षं विराजन्मनोहां शोणाम्बुजाक्षं। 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 प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्। कृपावारीकलो भास्वत्कटाक्षं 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 विराजन्मनोहां शोणाम्बुजाक्षं। प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्। कृपावारीकलोभास्वत्कटाक्षं विराजन्मनोहां शोणाम्बुजाक्षं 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 प्रयोगप्रदानप्रवाहैकदक्षं भजे कान्तिकान्तं परस्तोमदक्षम्।